भज गोविंदम बाय आदि शंकराचार्य। भज गोविंदम भज गोविंदम भज गोविंदम भज गोविंदम गोविंदम भज मूढ़मते संप्राप्ते सन्निहिते काले नहीं नहीं रक्षति डुकरुण करणे मूढ़ जहि धनागम तृष्णा कुरु सद्बुद्धि मनसि वितृष्णा यल्लभसे निज कर्मोपातम् वित्तम तेना विनोदय चित्तम नारी स्तन भरनाभिदेशम दृष्ट्वा मागा मोहावेशम एतन मां सवसादि विकारम मनसि विचिन्तय वारं वारं नलिनी दलगत जलमति तरलं तद्वजीवितमतिशय चपलं वेधि व्याधिभिमानग्रस्तम् लोकाशोकः हतं च समस्तम् यावद् वित्तोपार्जन सतः तावन् निज परिवारो रतः पश्चाज्जीवति जर जर देहे वार्तां कोऽपि न पृच्छति गेहे यावद् पवनो निवसति देहे तावत् पृच्छति कुशलं गेहे गतवति वायु देहापायी भार्या विप्यति तस्मिन् काये बालस्तावत् क्रीडासक्तः तरुणास्तावत् तरुणी सक्तः वृद्धास्तावत् चिन्तासक्तः परे ब्रह्मणि कोऽपि न सक्तः का ते कान्ता कस्ति पुत्रः संसारो यमतीव विचित्रः कस्य त्वं वा कुत आयातः तत्त्वं चिन्तय तदिह भ्रातः सत्सङ्गत्वे निसङ्गत्वम् निसङ्गत्वे निर्मोहत्वम् निर्मोहत्वे निश्चलतत्वम् निश्चलतत्वे जीवनमुक्तिः वयसि गते कः कामविकारः शुष्के नीरे कः कासारः क्षीरे वित्ते क
कह परिवार ज्ञाते तत्वे कह संसार मा कुरु धन जन यौवन गर्वम् हरति निमेषात् कालः सर्वम् मायामयमिदं खिल माहित्वा ब्रह्मपदं त्वं प्रविश्वदेत्वा सायं प्रातः शिशिर्वसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायु तदपि न मुञ्चते आशा वायुः द्वादश मञ्जरिकाभिरशेषः कथितो व्ययाकर्णाशेषः उपदेशो भो विद्यनिपुण्ये श्रीमच्छङ्कर भगवच्चरणे काते कांता धन गति चिंता वातुल किम तव नास्ति नियंता त्रिजगति सजन संगतिरेका भवति भवारण्यवतरणनौका झटिलो मुण्डीलुञ्चित केशः काषायाम्बर बहुकृत वेषः पश्यनपि च न पश्यति मूढः उदुरनिपीतम बहुकृतवेषः अङ्गम गलितम पलितम मुण्डम दशन विहीनम जतम टुण्डम वृथो याति गृहीत्वा दण्डम् तदपि न मुञ्चति आशा पिण्डम् अग्रे वहिनी पृष्ठे भानुः रात्रौ चुबक समर्पित जानुः करतल भीक्षत रुतल वासः तदपि न मुञ्चते आशा पाशः कुरुते गंगा सागर गमनम् व्रत परिपालन मत्वा दानम् ज्ञान विहीनः सर्वम् तेन मुक्तिं न भञ्जति जनम शतेन सुरमन्दिरतरुमूलनिवासः शय्या भूतल मञ्जनं वासः सर्वपरिग्रह भोगत्यागः कस्यं सुखं न करोति विरागः
योग रतो वा भोग रतो वा संग रतो वा संग हि वीणः यस्य ब्रह्मणि रमते चित्तम् नन्दति नन्दति नन्दत एव भगवत गीता किञ्चित् धीता गंगा जल लव कणिका पीता सकृदपि येन मुरारि समर्चा क्रियते तस्य यमेन चर्चा पुनरपि जननम पुनरपि मरणम् पुनरपि जननी जठरे शयनम् इहि संसारे बहु दुस्तारे कृपया पारे पाहि मुरारे रत्या चरपट विरचित कंथः पुण्या पुण्य विवर्जित पंथः योगी योग नियोजित चित्ता रमते बालो न मत्वा देव कस्त्वं कोहं कुत आयातः कामे जननी को मे तातः इति परिभावय सर्वं सारं विश्वं त्यक्त्वा स्वप्न विचारम् तव इमै चानत्र कविष्णुः व्यर्थं कोप्यसि मयसहिष्णु भव समचित्तः सर्वत्र त्वम् वाञ्छसि चिर यदि विष्णु त्वम् शत्रो मित्रे पुत्रे बन्धो मा कुरु यत्नं विग्रहसन्धौ सर्वस्मिन्नपि पश्यात्मानम् सर्वत्रो सृज भेदाज्ञानम् कामं क्रोधं लोभं मोहम् त्यक्त्वा आत्मन् भावय कोऽहम् आत्मज्ञानविहीना मूढः ते पच्यन्ते नरकनिगूढः ज्ञेयं गीता नाम सहस्रम् ध्येयं श्रीपतिरूपमजस्रम् नेयम सजन संगे चित्तम् देयम दीन जनाय च वित्तम् सुखत क्रियते रामा भोगः पश्चादंत शरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणम्
अर्थ मनर्थम भावय नित्यम् नास्ति इततः सुखलेश सत्यम् पुत्रादपि धन भाजाम् भीतिः सर्वत्र एषा विहिता रीतिः प्राणायामम् प्रत्याहारम् नित्य अनित्य विवेक विचारम् जाप्य समेत समाधि विधानम् पूर्ववधानम् महदवधानम् गुरु चरणाबुज निर्भर भक्तः संसारादि चिराद् भवमुक्तः सेन्द्रिय मानस नियमादेवम् द्रक्षसि निज हृदस्थम् देवम् मूढः कश्चन वैयाकरणो डुकुरुन कर्णाध्ययनाधुरिणः श्रीमशंकर भगवशिष्य बोधित आश्रित दोतित कर्णः भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढ़मते नाम स्मरणाद्धन्यमुपायम् नहि पश्यामो भवतरणे भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढ़मते संप्राप्ते सन्निहिते काले नहि नहि रक्षति डुकरुण करने भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढ़मते भज गोविंदम् भज गोविंदम् गोविंदम् भज मूढ़मते गोविंदम् भज मूढ़मते।